नमो नमः। केंद्रीय संस्कृत विश्वविद्यालयः नवदेहली तस्य अनौपचारिक संस्कृत शिक्षण केंद्रम् एतस्य संस्कृत भाषा दक्षता पाठ्यक्रमः दक्षता वर्गः। अत्र भवतां सर्वेषां हार्दं स्वागतम्। दक्षता पाठ्यक्रमः अत्र वयं क्षम्यताम् व्यवहार प्रदीपः इति पुस्तकं पठामः। व्यवहार प्रदीपः पुस्तकस्य प्रथमः भागः व्यवहार प्रदीपः पुस्तकस्य प्रथमः भागः प्रथमः भागः अत्र त्रयः स्तबकाः सन्ति। प्रथमः स्तबकः तत्र प्रथमः पाठः। प्रथमस्तबके आहत्य षट् पाठाः सन्ति। प्रथमस्तबके आहत्य कुल मिलाकर के षट् पाठाः सन्ति। प्रथमः पाठः अजन्त पुल्लिङ्गाः शब्दाः इति पाठ्यबिन्दुः अस्ति। प्रथमपाठस्य पाठ्यबिन्दुः अजन्त पुल्लिङ्गाः शब्दाः। एतं पाठं वयं पठितवन्तः। द्वितीयः पाठः अस्ति 22 पृष्ठसङ्ख्या अस्ति अजन्त स्त्रीलिङ्गाः शब्दाः। वयं दृष्टवन्तः स्त्रीलिङ्गान् शब्दान्। अजन्त स्त्रीलिङ्गाः शब्दाः के सन्ति? कः वक्तुं शक्नोति? अजन्त स्त्रीलिङ्गाः शब्दाः के सन्ति? कः वदति? कोऽपि न वदति वा? अहं वदामि। लता, बाला, माला, जन्मभूमिः, मूर्तिः, छदिः, संस्कृतिः, कलाकृतिः, कन्या, नदी, देवी। स्त्रीलिंग शब्द अजंत स्त्रीलिंग शब्दानां कति भेदाः सन्ति? कितने भेद हैं इनके? कौन कौन से भेद है अजंत स्त्रीलिंग के भेद? इकारांत, उकारांत। सत्यम। आकारांत, इकारांत, आकारांत, आकारांत, इकारांत, ह्रस्व इकारांत, उकारांत, ऋकारांत, ऋकारांतः, ओकारांत, ऋकारांतः, ओकारांतः। सर्वप्रथमम् आकारान्त स्त्रीलिंग शब्दाः। उत्तमम्। अपरं ह्रस्व इकारान्त स्त्रीलिंग शब्दाः। सम्यक्। अनन्तरं ह्रस्व इकारान्त अनन्तरं दीर्घ ईकारान्त शब्दाः। आकारान्त स्त्रीलिंग शब्दाः, ह्रस्व इकारान्त स्त्रीलिंग शब्दाः, दीर्घ ईकारान्त स्त्रीलिंग शब्दाः, उकारांत ह्रस्व उकारांत स्त्रीलिंग शब्दाः, दीर्घ ऊकारांत स्त्रीलिंग शब्दाः।
ऋकारान्त स्त्रीलिंग शब्दाः अपि च ओकारान्त स्त्रीलिंग शब्दः गो प्रथमा विभक्ति एकवचने गौः इति सन्ति। सुन्दरम्। अस्तु तर्हि ह्रस्व एकारान्त स्त्रीलिंग शब्द द्वित्रिशब्दान् एकवचने द्विवचने बहुवचने कः वक्तुं शक्नोति? अश्विनी महोदय स्वागतम्। आम् ह्रस्व इकारान्त स्त्रीलिंग शब्दाः भूमिः भूमि भूमयः कृतिः कृती कृतयः। सुन्दरं, बहु उत्तमम्। अहं वदामि। हा वदतु। दीर्घ इकारान्त स्त्रीलिंग शब्दाः मूर्तिः मूर्ति मूर्तयः जन्मभूमिः जन्मभूमि जन्मभूमयः। सुन्दरम्। हाँ, अन्यः ह्रस्व उकारान्त स्त्रीलिंग शब्दाः कः वदति? अहं वदामि। आम् वदतु। धेनुः धेनु धेनवः रज्जु रज्जुः रज्जु रज्जवः। आम्। हाँ, दीर्घ ऊकारान्त स्त्रीलिंग शब्दाः भ्रूः भ्रुवौ भ्रुवः भ्रुवः। सुन्दरम्। हाँ, दीर्घ ईकारान्त स्त्रीलिंग शब्दाः नदी वाणी हाँ, वाणी नदी वदतु, सम्यक् अस्ति। नद्यौ नद्यः यः सुन्दरम्। पुत्री पुत्रौ पुत्रः घटी घट्यौ घट्यः। सुषमा महोदय केपि एकक्षणं। सुषमा महोदय अधुनापि ध्वनिः सम्यक् नास्ति वा? सुषमा महोदय ध्वनिः अधुना सम्यक् अस्ति वा? हाँ आचार्य अभी आ रही है। पहले मैं हाँ, लेफ्ट होके अस्तु। फिर ज्वाइन हो गई इसलिए हाँ, अस्तु जी अस्तु, धन्यवाद। सम्यक् अस्ति। ह्रस्व इकारान्त दीर्घ ईकारान्त ह्रस्व उकारान्त दीर्घ ऊकारान्त अनन्तरं ऋकारान्त शब्दाः। ऋकारान्त शब्द विषये एकवचनं द्विवचनं बहुवचनं कः वदति? मातृ हाँ, मात्रा मातरौ मातरः। सुन्दरम्। हाँ, अन्यः भिन्नः कोऽपि शब्दः अस्ति कः वदति? हम वदामि महोदय। हाँ, शिल्पा महोदय। दुहितृ भिन्नः दुहिता माता समानः न माता। स्वश्रु हाँ, ओके हाँ स्वश्रु स्वसा स्वसारौ स्वसारः। हाँ, सुन्दरम्। अस्तु तर्हि अधुना वयम् अग्रे चलामः ईकारान्त स्त्रीलिंग शब्दानां पाठं प्रति। वयं परिचयं प्राप्तवन्तः ईकारान्त शब्दाः के सन्ति, अत्र प्रातिपदिकं किं, प्रथमा विभक्ति एकवचनं किं, द्विवचनं किं, बहुवचनं किं, तेषां वाक्यानाम् अभ्यासम् अपि कृतवन्तः। अभ्यासलेखनं चलति। अधुना अग्रे अस्ति पाठः अजन्त स्त्रीलिंग शब्दानां पाठः। अजंत मतलब
स्वर अंत में है जिसके, किंतु ते शब्दः स्त्रीलिंगे सन्ति। आ अंत वाले, ई अंत वाले, ई अंत वाले, उ अंत वाले, ऊ अंत वाले, ऋकारांत, ओ ओकारांत, एतादृशाः ये स्त्रीलिंग शब्दाः सन्ति। संस्कृत भाषायां ये स्त्रीलिंग शब्दाः सन्ति। एते सर्वे अजन्त स्त्रीलिंग शब्दाः सन्ति। एतेषां पाठः इत्युक्ते एतस्मिन् पाठे स्थूलाक्षरेण तेषां प्रयोगः अस्ति। पृष्ठ संख्या 35 व्यवहार प्रदीपः पुस्तकं प्रथमः भागः प्रथमः स्तबकः। पृष्ठ संख्या 35 अजन्त स्त्रीलिंगाः शब्दाः पाठ्यबिन्दुः अस्ति। पाठस्य नाम भारतस्य प्रतिष्ठे द्वे। पाठं कः पठति? भवत्सु कोऽपि प्रयत्नं करोतु। सोनल चौहान, सोनल महोदय स्वागतम्। आम्, अस्माकं देशस्य नाम भारतवर्षम्। एषः एकः बहुभाषाभाषी देशः अस्ति। अत्र बहवः प्रदेशाः सन्ति। एषु प्रदेशेषु बहव्यः भाषाः व्यवह्रिताः भवन्ति। प्राचीनकाले अस्य देशस्य भाषा संस्कृतम् एव आसीत्। तिष्ठतु एकवारम्। आम्, एषु प्रदेशेषु अग्रे किं लिखितमस्ति? बहव्यः। बहव्यः अथवा बह्व्यः? बह्व्यः। बह्वी इति शब्दः ईकारान्त स्त्रीलिङ्गे। बह्वी, बह्व्यौ, बह्व्यः। बह अपूर्णः नास्ति। अग्रे शब्दस्य भाषाः, अग्रे किं लिखितमस्ति? बह्व्यः भाषाः व्यवह्रिताः। व्यवह्रिताः य नास्ति, व्यवहृताः, व्यवहार व्यवहृताः भवन्ति। पुनः पठतु एतत् वाक्यम्। एतेषु प्रदेशेषु बह्व्यः भाषाः व्यवह्रिताः भवन्ति। व्यवहृताः व्यवहृताः भवन्ति। प्राचीनकाले अत्र वाक्यत्रयं वाक्यचतुष्टयम् अत्र अस्ति, वयं पठितवन्तः। अत्र पाठ्यबिन्दुः अस्माकम् अस्ति, तस्य प्रयोगः अस्ति वा? अत्र प्रथम परिच्छेदे पाठ्यबिन्दु अजन्त स्त्रीलिंग शब्दानां प्रयोगः अस्ति वा? अत्र भाषा भाषा सन्दर्भ भाषा इति कीदृशः शब्दः? आकारान्त स्त्रीलिंग। आकारान्त स्त्रीलिंग शब्दः सम्यक् अस्ति। एकवचने भाषा, बहुवचने भाषाः। अस्तु, भाषा इति शब्दः तु अस्ति एव, इतोपि कोऽपि नूतनः शब्दः अस्ति वा? अत्र प्रयोगे अस्ति वा? अजन्त स्त्रीलिंग शब्दानां बोल्ड नास्ति, किन्तु शब्दः अस्ति, प्रयोगः अस्ति, एवमस्ति वा किमपि? भाषी न, भाषी इति नास्ति। भाषते इति नास्ति। प्रदेशाः स्त्रीलिंग बह्वी बहुवचन है। हाँ, बह्वी, बह्व्यौ, बह्व्यः। भूमि महोदय, भवत्याः मोबाइल तः प्रलयः आगच्छति, भूकंपः आगच्छति। आपका मोबाइल हिल रहा है शायद, या माइक हिल रहा है। नाम भूमि है इसलिए भूकंप आ रहा है, ऐसा तो नहीं है ना? अस्तु, तो यहाँ पर हम क्या ध्यान रखेंगे जब हम इसको पढ़ते हैं? अस्माकं देशस्य नाम भारतवर्षम्। एषः एकः बहुभाषाभाषी देशः अस्ति। अत्र बहवः प्रदेशाः सन्ति।
एषु प्रदेशेषु बह्व्यः एषु प्रदेशेषु बह्व्यः भाषाः व्यवहृताः भवन्ति। बह्व्यः इति बहुवचनम् अस्ति स्त्रीलिङ्गस्य ईकारान्त स्त्रीलिङ्ग। भाषाः स्त्रीलिङ्गमस्ति आकारान्त स्त्रीलिङ्ग बहुवचनम् भवति। तर्हि व्यवहृता इत्यपि भाषे व्यवहृते भवतः भाषाः व्यवहृताः भवन्ति एतदपि स्त्रीलिङ्गे। एषु प्रदेशेषु बह्व्यः भाषाः व्यवहृताः भवन्ति। प्राचीनकाले अस्य देशस्य भाषा संस्कृतम् एव आसीत्। यदा वयं पाठं पठामः तर्हि अस्माकम् इति किं प्रातिपदिकं, कः शब्दः, का विभक्तिः सर्वम् अवगच्छन्ति, स्मरन्ति अथवा उपरिष्टात्? अस्मत् शब्दस्य षष्ठी एकवचनं, षष्ठी बहुवचनं। षष्ठी अस्मद् शब्दस्य षष्ठी विभक्ति बहुवचनं। सर्वे स्मरन्ति अथवा केचन स्मरन्ति? हाँ, यदि वयं न स्मरामः तर्हि दक्षता पाठ्यक्रमे किञ्चित् परिश्रमः इतोपि अधिकः आवश्यकः। एतत् स्मरणीयमस्ति, विस्मरणार्थं नास्ति। देशस्य किं प्रातिपदिकं, का विभक्तिः, किं वचनं, कः वदति? षष्ठी विभक्ति एकवचनम्। देशः पुल्लिङ्ग शब्दस्य षष्ठी विभक्ति एकवचनं। हाँ, ईकारान्त स्त्रीलिङ्ग शब्दस्य षष्ठी एकवचनं, सत्यं खलु? न तर्हि अकारान्त पुल्लिङ्ग शब्दः। अकारान्त पुल्लिङ्ग शब्दः। तर्हि कः वदिष्यति एतत्? अधुना पश्यन्तु, अकारान्त इकारान्त उकारान्त बहु क्वालिटीस् सन्ति, अतः एतदपि वक्तव्यं। किमन्तः शब्दः, किं प्रातिपदिकम्। नाम इति शब्दविषये अधुना अहं न वदामि। नाम शब्दविषये वयम् अनन्तरं पठिष्यामः। तर्हि नाम शब्द नपुंसकलिङ्गे अस्ति, प्रथमा एकवचनम् अस्ति, एतत् स्मरन्तु। अग्रे एतेषां प्रयोगः आगच्छति, वयं षष्ठे पाठे एतस्य विषये पठिष्यामः। भारतवर्षं कीदृशः शब्दः, किं प्रातिपदिकं, का विभक्तिः, किं वचनं, कः वदति? द्वितीया विभक्ति द्वितीया एकवचनम्। अन्यः कोऽपि? नहीं, प्रथमा एकवचनं नपुंसकलिङ्ग शब्दः। हाँ, नपुंसकलिङ्ग शब्दः अस्ति, प्रथमा एकवचनम्। प्रथमा एकवचनं। देशस्य नाम भारतवर्षम्, अत्र क्रियापदम् अस्ति। अस्माकं देशस्य नाम भारतवर्षम् अस्ति। अस्ति, भवति इति क्रियापदानां प्रयोगः भवति, तर्हि प्रायः प्रथमा विभक्तिः भवति। अस्तु, अग्रे एवमेव यदा वयं पाठं पूर्णं पठामः, तर्हि प्रत्येकं शब्दं पश्यामः। अत्र किं प्रातिपदिकं, का विभक्तिः, किं वचनं, किं प्रातिपदिकम् इत्यादि सर्वं चिन्तनं मनसि एव भवतु, किन्तु ध्याने आगच्छतु। तर्हि शीर्षकमस्ति भारतस्य प्रतिष्ठे द्वे। भारतस्य किं प्रातिपदिकं, का विभक्तिः, किं वचनं, कः वदति? भारतस्य किं प्रातिपदिकं, का विभक्तिः, किं वचनं, किं लिङ्गम्? भारत षष्ठी विभक्ति एकवचन भारत प्रातिपदिक। उत्तमः प्रयत्नः, किन्तु किम् अन्तः शब्दः, किं लिङ्गम्? नपुंसकलिङ्गः भारत। हाँ, भारतम, भारतवर्षम नपुंसकलिंग शब्द अस्ति, पुल्लिंग शब्द नास्ति। भारतम, देश का नाम जब भारत करके आएगा तो वो शब्द नपुंसकलिंग रहेगा, पुल्लिंग नहीं है। भारतम, भारते, भारतानि, एतस्य षष्ठी विभक्ति एकवचनम्।
भारतस्य भारतदेशस्य प्रतिष्ठे द्वे प्रतिष्ठे किं प्रातिपदिकं का विभक्तिः किं वचनम् प्रतिष्ठा आकारांत स्त्रीलिंग शब्दस्य षष्ठी एकवचनम सप्तमी एकवचन सप्तमी एकवचन सुंदरम आकारांत स्त्रीलिंग शब्दस्य षष्ठी एकवचनम अथवा सप्तमी एकवचनम आकारांत स्त्रीलिंग शब्दस्य रूपाणि स्मरति वा रेखा महोदय ना रॉन्ग है मालायाम है तो तर्हि प्रतिष्ठा प्रतिष्ठे प्रतिष्ठाः पश्यतु प्रथमा द्विवचनम प्रथमा द्विवचनम प्रथमा द्विवचनम सम्यक् द्वे इति का विभक्तिः किं वचनम् किं प्रातिपदिकम् दो एकम द्वे नपुंसकलिंग नपुंसकलिंग स्त्रीलिंगे किं भवति द्वे शब्द द्वय द्वयः भवति सोनल महोदय आपके पीछे से भी बहुत शोर हो रहा है नॉइस बहुत ज्यादा है माइक आपका स्थिर नहीं है या कुछ पीछे आवाज ज्यादा है एक बार हम कोई नहीं है मैं अकेली घर में बंद करके बैठी हूँ तो नेटवर्क समस्या होगी शोर बहुत आ रहा है आपकी आवाज कम आ रही है पीछे से ज्यादा आ रही है आवाज एक बार थोड़ा सा चेक कीजिए हाँ प्रतिष्ठे द्वे प्रतिष्ठा एका प्रतिष्ठे द्वे प्रतिष्ठाः तिस्रः प्रतिष्ठाः चतस्रः संख्यावाचक शब्द अस्ति तस्य प्रथमा एकवचने एक शब्दस्य रूपाणि भवन्ति एकः अथवा एकम अथवा एका द्विशब्द अस्ति तर्हि तस्य प्रयोगः सर्वदा द्विवचने भवति पुल्लिङ्गे द्वौ स्त्रीलिङ्गे द्वे अत्र नपुंसकलिङ्गं नास्ति स्त्रीलिङ्गम् अस्ति नपुंसकलिङ्गे अपि द्वे इति प्रयोगः भवति तर्हि एकः द्वौ त्रयः चत्वारः इति पुल्लिङ्गे एकं द्वे त्रीणि चत्वारि इति नपुंसकलिङ्गे एका द्वे तिस्रः चतस्रः इति स्त्रीलिङ्गे चतुः पर्यन्तं भेदः अस्ति पंच षट् नपुंसकलिङ्गे पुल्लिङ्गे स्त्रीलिङ्गे कोऽपि भेदः नास्ति समानम् अस्ति तर्हि भारतस्य प्रतिष्ठे द्वे स्तः अत्र क्रियापदम् आवश्यकमस्ति नास्ति एतत् सुभाषितस्य अंशरूपम् अस्ति भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा इति सुभाषितम् अस्ति भारतस्य द्वे प्रतिष्ठे स्तः भारत की दो प्रतिष्ठाएं हैं प्रतिष्ठा इत्युक्ते किं जानाति वा कोऽपि प्रतिष्ठा विशेषता स्पेशलिटी हाँ विशेषता गौरवम समाज में इसको बहुत प्रतिष्ठा प्राप्त हुई प्रतिष्ठा मतलब गौरव सम्मान भारतस्य द्वे गौरवे स्तः गौरवं गौरवे गौरवाणि किं किं गौरवम् अस्ति एकं संस्कृतम् एकम एका प्रतिष्ठा का अस्ति संस्कृतं संस्कृत भाषा द्वितीया प्रतिष्ठा का अस्ति भारतस्य संस्कृति संस्कृतिः इकारांत स्त्रीलिंग शब्दः हाँ संस्कृतम् इति शब्दः नपुंसकलिङ्गे संस्कृतं किन्तु संस्कृत भाषा इति स्त्रीलिङ्गे एतत् स्मरन्तु हा संस्कृतम् इति पुल्लिंग शब्दः नास्ति भारतं संस्कृतम् इति नपुंसकलिंग शब्दाः भारतस्य द्वे प्रतिष्ठे के स्तः संस्कृतं संस्कृतं संस्कृतिः संस्कृतिः हाँ संस्कृतं संस्कृतिः च इति भारतस्य द्वे प्रतिष्ठे स्तः सुंदर अस्माकं देशस्य नाम किम् अस्माकं देशस्य नाम भारतवर्षम्
भारतवर्षम कस्य देशस्य केषां देशस्य नाम भारतवर्षम? अस्माकं देशस्य नाम भारतवर्षम् अस्माकं देशस्य नाम भारतवर्षम। सुन्दरम्। एषः कीदृशः देशः अस्ति? एषः बहुभाषा एषः बहुभाषाभाषी एष बहवः भाषाः व्यवहारः भवन्ति। न, एषः बहुभाषाभाषी देशः अस्ति। एषः एकः बहुभाषाभाषी देशः अस्ति। बहुभाषाभाषी, कुछ शब्द आएंगे जो आपके लिए अपरिचित होंगे, किंतु आपको थोड़ा सा लग सकता है कि ये स्त्रीलिंग शब्द है अथवा लिंग भ्रम हो सकता है, तो वहां पर मैं आपको बता देता हूं, आप चाहे तो नोट कर लीजिए। बहुभाषाभाषी, एषः प्रथमा विभक्ति एकवचनम, एतत् शब्दस्य इति जानन्ति, एकः अपि बहुभाषाभाषी समानम, एकः एकवचनम पुल्लिंगे, और देशः अपि प्रथमा विभक्ति एकवचनम। तर्हि एतेषां सर्वेषां विशेष्य विशेषणम् इति व्यवस्था अस्ति। तर्हि बहुभाषाभाषी क्या अंत वाला है वो बाद में हम सीखेंगे, किंतु पुल्लिंगः अस्ति, प्रथमा विभक्ति एकवचनम अस्ति। ठीक है, नोट कुर्वन्तु, एक एक पुल्लिंगे। बहुभाषाभाषी शब्द कति प्रदेशः महोदय? हाँ, पुल्लिंग अस्ति, प्रथमा विभक्ति एकवचनम, प्रथमा एकवचन। अन्यत् विशिष्टं वयम् अग्रे पठिष्यामः। ओके, हाँ, इतना लिख लीजिए, नोट कर लीजिए। अस्तु, अत्र बहवः प्रदेशाः सन्ति। अत्र कति प्रदेशाः सन्ति? अत्र बहवः प्रदेशाः सन्ति। कुत्र बहवः प्रदेशाः सन्ति? भारतवर्षे बहवः प्रदेशाः सन्ति। सभी मिलकर के बोल रहे हैं, किसी को सुनने में कठिनाई तो नहीं हो रही? न आवाज डिस्टर्ब तो नहीं हो रही किसी को? न हाँ, तर्हि सम्यक् अस्ति। अस्तु, सोनल महोदय अग्रे अनुवर्तयतु। आम् महोदय। शीर्षकं सर्वेषां स्पष्टं खलु? आम्। हाँ, तर्हि अग्रे अपि वयं यथा पठामः पाठं, तर्हि पाठस्य यः शब्दः आगच्छति तस्य विश्लेषणं, किं प्रातिपदिकं, का विभक्तिः, किं वचनं, किं लिङ्गम् इति सर्वं मनसि एव चिन्तनं समाधानं च भवतु। यस्य समाधानं न भवति, यथा बहुभाषाभाषी सन्देहः अस्ति तर्हि अंडरलाइन कुर्वन्तु, रेखाङ्कनं कुर्वन्तु। अस्तु, अनुवर्तयतु अग्रे। संस्कृत भाषा भारतीय भाषाणां जननी अस्ति। अनया भाषया सर्वाः प्रान्तीय भाषाः अनुप्राणिताः प्रभाविताः च सन्ति। इयं भाषा अतीव सरला मधुरा च अस्ति। श्रुतिः स्मृतिः उपनिषत् पुराणं दर्शनम् अन्यानि च शास्त्राणि संस्कृते एव रचितानि सन्ति। श्रुतयः चतस्रः सन्ति, ऋक् यजुः साम अथर्वा इति। श्रुतीनाम् आशयं स्मृतयः प्रतिपादयन्ति। अद्यपि बह्व्यः स्मृतयः सन्ति, तथापि मनुस्मृतिः याज्ञवल्क्यस्मृतिः च इति द्वे स्मृति प्रसिद्धे स्तः। उत्तमं, बहु सुन्दरं, पर्याप्तम्। धन्यवादः। संस्कृत भाषा प्राचीन काले अस्य देशस्य भाषा किम् आसीत्? जननी। प्राचीन काले अस्य देशस्य भाषा का आसीत् अथवा किम् आसीत्? संस्कृतं। प्राचीनकाले अस्य देशस्य भाषा संस्कृतम् एव आसीत्। हाँ, भारतवर्षस्य अधुना यथा व्यवहार भाषा प्रति प्रान्तं भिन्ना भिन्ना अस्ति। महाराष्ट्रे मराठी भाषा, गोवा प्रदेशे कोंकणी भाषा, मराठी भाषा अथवा आंग्ल भाषा, एवमेव गुजराते गुजराती भाषा, उत्तर भारते प्रायः हिंदी भाषा, पंजाबे पंजाबी भाषा, गुरुमुखी लिपिः। भिन्न भिन्न प्रदेशेषु भिन्नाः भाषा। दक्षिणे कर्णाटके कन्नड़ भाषा,
केरले मलयालम भाषा, तमिलनाडु तमिल भाषा, आंध्र प्रदेशे तेलंगाना प्रदेशे च तेलुगु भाषा। एवं भिन्न भिन्न प्रदेशेषु बंगाल, उड़ीसा, असम एतेषां प्रान्तानां स्वस्व भिन्नाः भाषाः सन्ति। इत्युक्ते प्रान्तानुसारं भिन्न भिन्नाः भाषाः सन्ति। किन्तु पुराकाले प्राचीन काले एवं न आसीत्। संपूर्ण भारत देशे एका एव भाषा आसीत्। तदानीं भारतम् इत्युक्ते कश्मीरतः कन्याकुमारी, गुजराततः असम अथवा मिजोरम त्रिपुरा पर्यन्तम् एव न, किन्तु आर्यावर्त इति नाम आसीत्। बहु विस्तृतः देशः आसीत्। तदानीं गान्धार इत्यपि भारते आसीत्। श्रीलंका अपि भारतस्य एव अंशः आसीत्। ब्रह्मावर्तः, आर्यावर्तः इति एतस्य देशस्य नामानि। एतस्य संपूर्ण देशस्य अफगानिस्तान देशस्य अधुना भाषा अफगानी अस्ति। तत्रापि प्रान्तानुसारं भिन्न भिन्नाः भाषा। वर्तमाने पाकिस्तान इति देशः भिन्नः, तत्र भिन्नाः भाषा। बर्मा इत्यपि भारतस्य अंशः आसीत्। तदानीं सम्पूर्णं मानचित्रम् आर्यावर्त नाम्ना प्रसिद्धं, किन्तु सम्पूर्ण प्रदेशस्य एका एव भाषा आसीत्। सा च भाषा संस्कृतम्। संस्कृतम् एव आसीत्। एव इत्युक्ते अन्यः विकल्पः नास्ति। रात्रौ अहं दुग्धम् एव पिबामि, अन्यत् किमपि न पिबामि। उपवास समये अहं फलम् एव खादामि, इत्युक्ते अन्नं न खादामि, इतोपि भिन्नं किमपि न खादामि। किं खादामि? फलम् एव। फलम् एव। इत्युक्ते फलं त्यक्त्वा भिन्नम् अन्यत् किमपि न। एव इत्युक्ते हि, संस्कृत हि थि। संस्कृतम् एव आसीत्। अतः सर्वाणि अपि शास्त्राणि अस्माकं सन्ति, तानि संस्कृतभाषायां रचितानि सन्ति। कश्मीरे पश्यन्तु, कर्णाटके पश्यन्तु, उत्तरभारते, दक्षिणभारते, मध्यभारते, सर्वत्रापि संस्कृतं समानरूपेण उपलब्धं भवति। न केवलं भारते, यत्र अधुना गान्धारम् अस्ति तत्रापि तक्षशिला इति गुरुकुलम् आसीत्, नालन्दा गुरुकुलम् आसीत्। अन्येपि बहवः विद्यापीठाः आसन्। सर्वेषां विद्यापीठानां गुरुकुलानां व्यवहारभाषा संस्कृतम् एव आसीत्। विषयाः भिन्नाः भिन्नाः आसन्। गणितं, विज्ञानं, ज्योतिषं, खगोलशास्त्रं, भौतिकी, वास्तुशास्त्रं, बहुविधाः विषयाः, समुद्रविज्ञानं, सर्वमपि संस्कृतभाषायाम् आसीत्। किन्तु अधुना नास्ति। आसीत्, अधुना अल्पम् अस्ति, पूर्णरूपेण नास्ति। अतः संस्कृतभाषा भारतीयभाषाणां जननी अस्ति। संस्कृतभाषा यद्यपि विश्वस्य सर्वासां भाषाणां जननी अस्ति, किन्तु पुनरपि प्रामाणिकरूपेण यदि वयं वदामः, प्रमाणपुरस्सरं वदामः, तर्हि अत्र एतत्तु वयं निश्चितरूपेण वक्तुं शक्नुमः। संस्कृतभाषा भारतीयभाषाणां जननी अस्ति। यदि विवादः न आवश्यकः, यतोहि आधुनिकाः विद्वांसः अत्र मतभेदं कुर्वन्ति, तर्हि तेषां मतभेदं न पश्यामः, तर्हि एतावत्तु वयं वक्तुं शक्नुमः। सर्वासु भाषासु एतस्याः व्यवहारः, एतस्याः शब्दाः, एतस्याः व्याकरणस्य अंशाः उपलब्धाः भवन्ति। अतः किम् उच्यते? भारतीयभाषाणां जननी संस्कृतम् अस्ति। संस्कृतं भारतीयभाषाणाम् इति किं प्रातिपदिकं, का विभक्तिः, किं वचनं, किं लिङ्गं, कः वदति? भाषा शब्दस्य स्त्रीलिंग शब्दस्य षष्ठी बहुवचनम्। आकार स्त्रीलिंग शब्द भाषा। भारतीय भाषा सम्पूर्ण एकः शब्दः अस्ति। मध्ये चिह्नम् अस्ति, हाइफन इति चिह्नम् अस्ति, अतः सम्पूर्णः एकः शब्दः। भारतीय भाषा, भारतीय भाषे, भारतीय भाषाः। भारतीय भाषा इति आकारांत स्त्रीलिंग शब्दस्य षष्ठी विभक्ति एकवचनम्। आकारांत स्त्रीलिंग,
जननी अस्ति। संस्कृत भाषा भारतीय भाषाणां का अस्ति? जननी अस्ति। जननी भारतीय भाषाणां जननी अस्ति। अनया भाषया सर्वाः प्रान्तीय भाषाः अनुप्राणिताः प्रभाविताः च सन्ति। अनया भाषया, अनया इति लिखन्तु। अत्र किं प्रातिपदिकम् अस्ति? इदं प्रातिपदिकम्। किं प्रातिपदिकम् अस्ति? इदं। इदं प्रातिपदिकम् अस्ति। यथा वयं पठितवन्तः एतद् प्रातिपदिकम्, एतद् शब्दः, एतद् शब्दस्य अर्थः अस्ति तथैव इदम्। इदम् इति मकारान्त प्रातिपदिकम्। पुल्लिङ्गे भिन्नः शब्दः भवति, अयम् इति, स्त्रीलिङ्गे इयम् इति शब्दः भवति। अग्रे वयं पठिष्यामः। किन्तु तृतीया विभक्ति एकवचनं भवति अनया, स्त्रीलिङ्गे। एषा भाषा, इयं भाषा। अनया भाषया इत्युक्ते एतया भाषया। एतया भाषया, संस्कृत भाषया सर्वाः प्रान्तीय भाषाः। प्रान्तीय भाषाः इत्युक्ते प्रत्येकं प्रान्तस्य याः भाषाः सन्ति। अधुना अहं प्रत्येकं प्रान्तस्य नाम उक्तवान्। तेषां प्रान्तस्य याः भाषाः सन्ति ताः भाषाः अनुप्राणिताः प्रभाविताः च सन्ति। संस्कृत भाषया प्रभाविताः सन्ति इति तु स्पष्टं खलु सर्वेषां? प्रभाविताः इति अर्थं जानन्ति? संस्कृत भाषायाः प्रभावः तत्र अस्ति। तत्र संस्कृत भाषायाः प्रभावः तासु भाषासु दृश्यते, स्पष्टः भवति। अनुप्राणितः इत्युक्ते उससे प्राणी थे, उससे जीवित है, ऐसा कह सकते हैं। अनुप्राणित इत्युक्ते जीवित। यदि संस्कृत भाषा का अंश निकाल दे तो बहुत सारी प्रांतीय भाषाओं का अस्तित्व समाप्त हो जाएगा या खतरे में आ जाएगा। मतलब उन भाषाओं की जीवन रक्षक प्रणाली संस्कृत भाषा है। जीवन तत्व जो होता है वो संस्कृत भाषा से मिलता है उन भाषाओं को। अनुप्राणिताः, अनुजीविताः, संस्कृत भाषा के आश्रय से उनका व्यवहार या अस्तित्व है। इयं भाषा, इयम् इति किं प्रातिपदिकम्? इदं। इदं। हाँ, इदं प्रातिपदिकम स्त्रीलिंगे। अभी अभी मैंने बताया था ना। हाँ, इयम् इत्युक्ते इदं प्रातिपदिकम स्त्रीलिंगम। इयम्, इमे, इमाः, इयं भाषा, इमे भाषे, इमाः भाषाः। वदन्तु एकवारम्। इयं भाषा, इयं भाषा, इमे भाषे, इमे भाषे, भाषे, इमाः भाषाः। भाषाः। वक्तुं शक्नुवन्ति खलु? स्मरन्ति? इयम्, इमे, इमाः, इयं भाषा। इयम्, इमे, इमाः। इयम् इत्युक्ते एषा। इयं पर्यायवाची शब्द एषा। इयम्, इमे, इमाः, एषा, एते, एताः। एषा भाषा अतीव सरला अस्ति, अतीव मधुरा अस्ति। इयं भाषा अतीव सरला अस्ति, इयं भाषा अतीव मधुरा अस्ति। इयं भाषा अतीव सरला मधुरा च अस्ति। एतत् वाक्यं स्पष्टं खलु? अर्थस्य आवश्यकता नास्ति किल? अस्तु। श्रुतिः, स्मृतिः, उपनिषत्, पुराणं, दर्शनं। कस्य नामानि एतानि? श्रुतिः कस्य नाम? श्रुतिः, हाँ,
ग्रन्थानां नामानि एतानि श्रुतिः स्मृतिः उपनिषत् पुराणं दर्शनम् एतानि शास्त्राणां नामानि ग्रन्थानां नामानि। श्रुतिः इत्युक्ते वेदः। श्रुतिः इत्युक्ते कः? वेदः। वेदः हाँ, वेदाः कति सन्ति जानन्ति खलु? 4 चत्वारः चत्वारः वेद वेदाः 4 सन्ति। सम्यक्। श्रुतिः स्मृतिः इति शब्दद्वयं कीदृशं? किं प्रातिपदिकं, का विभक्तिः, किं लिङ्गं, कः वदति? श्रुति श्रुति इकारान्त पुल्लिंग शब्द श्रुतिः श्रुति श्रुतयः श्रुतयः श्रुति प्रातिपदिकम् स्मृति स्मृतयः स्मृति प्रातिपदिकम्। हाँ, सम्यक् अस्ति। श्रुतिः श्रुति श्रुतयः स्मृतिः स्मृतिः स्मृति स्मृतयः। इकारान्त स्त्रीलिंग शब्द। अग्रे अस्ति उपनिषत् पुराणम्। उपनिषत् इति शब्दविषये वयम् अग्रे पठिष्यामः। किमन्तः शब्दः? एषः अजन्त शब्दः नास्ति। उपनिषत् शब्दः अजन्तः अस्ति वा? न हाँ, अजन्तः नास्ति, हलन्तः अस्ति। हलन्तः अस्ति। अस्तु। पुराणं दर्शनं। दर्शनमपि हलन्त शब्दः अथवा अजन्त शब्दः? हलन्त शब्द। दर्शनं दर्शनं हलन्त अथवा अजन्त? नहीं अजंत नपुंसकलिंग शब्द। अजन्त। हाँ, दर्शनम् अजन्त शब्द अस्ति। दर्शन अकारान्त शब्द अस्ति नपुंसकलिंग, किन्तु प्रथमा विभक्ति एकवचने भवति। दर्शनं दर्शने दर्शनानि। किन्तु उपनिषत् शब्दः तादृशः नास्ति, सः हलन्त शब्दः अस्ति। तद्विषये अग्रे वयं पठिष्यामः हलन्त शब्दानां पाठे। तर्हि म अन्तदेख्य पुराणं दर्शनम् इति दृष्ट्वा संस्कृतम् इति दृष्ट्वा सर्वे अपि हलन्त शब्दः इति न भावनीयम् इति निश्चयः मास्तु। येषां शब्दानां प्रातिपदिकं वयं पठितवन्तः अजन्त हलन्त तत् स्मरणीयम्। श्रुतिः स्मृतिः उपनिषत् पुराणं दर्शनम् अन्यानि च शास्त्राणि। श्रुतिः संस्कृते एव रचिता अस्ति। स्मृतिः संस्कृते एव रचिता अस्ति। उपनिषत् संस्कृते एव रचिता अस्ति। पुराणं संस्कृते एव रचितम् अस्ति, रचना अस्ति। दर्शनं संस्कृते एव रचितम् अस्ति, रचितं रचिते रचितानि। अन्यानि शास्त्राणि रचितानि बहुवचनम्। अवगच्छन्ति खलु एतत् सर्वं? संस्कृते एव रचितानि सन्ति इत्युक्ते किम्? संस्कृत में ही रचाई गए हिंदी में संस्कृत में ही है। संस्कृत में ही रचे गए हैं। किंतु आज आप देखते हैं वेद हिंदी भाषा में मिलते हैं, पुराण मिलते हैं, गीता मिलती है, महाभारत दर्शन सभी शास्त्र हिंदी में मिलते हैं। तो ये वाक्य तो गलत नहीं हो जाएगा? संस्कृते एव रचितानि सन्ति न अनुवाद है, भाषांतर है। अनुवाद है ना। हाँ, एतेषां ग्रन्थानां रचना संस्कृते अस्ति, अनन्तरं भाषान्तरं कृतमस्ति, अनुवादः कृतः अस्ति। रचना नास्ति हिंदी भाषायां। हिंदी भाषायाम् अनुवादः अस्ति, ट्रांसलेशन अस्ति। अतः रचना भिन्ना अस्ति, अनुवादः भाषान्तरं वा भिन्नं भवति। श्रुतिः श्रुति श्रुतयः बहुवचनं। श्रुतयः चतस्रः सन्ति। श्रुति शब्दः पुल्लिंग स्त्रीलिंग अथवा नपुंसकलिंग? स्त्रीलिंग। स्त्रीलिंग। इकारांत स्त्रीलिंग। इकारांत स्त्रीलिंग। अतः श्रुतिः एका अस्ति, श्रुति द्वे स्तः, श्रुतयः तिस्रः सन्ति, श्रुतयः चतस्रः सन्ति। एका द्वे तिस्रः चतस्रः। अवगतं खलु? एका स्त्रीलिंग प्रयोग।
वेद शब्दः पुल्लिंगे, वेदः एकः, वेदौ द्वौ, वेदाः त्रयः, वेदाः चत्वारः। वेद शब्द पुल्लिंगे तरी चतस्रः न भवति, चत्वारः वेदाः। किन्तु श्रुति शब्दः स्त्रीलिंगे। एक ही वस्तु के, एक ही पदार्थ के, एक ही व्यक्ति के नाम दो लिंग में हो सकते हैं, संस्कृत भाषा में संभव है। तो जो शब्द जिस लिंग में है उसके आधार पे आने वाला विशेष्य शब्द, विशेषण शब्द दोनों ही उसी लिंग के समान रूप से प्रयोग होंगे। यदि श्रुति स्त्रीलिंग है तो चतस्र ये संख्या भी स्त्रीलिंग में, वेद शब्द पुल्लिंग में है तो चत्वारः ये पुल्लिंग का प्रयोग होगा। श्रुतयः कति सन्ति? श्रुतयः चतस्रः सन्ति। श्रुतयः चतस्रः सन्ति। का का श्रुतिः अस्ति? चतस्रः श्रुतयः यजुः यजुः शाम अथर्वा इति। सन्ति। ऋक् यजुः साम अथर्वा इति। ऋग्वेदः यजुः यजुर्वेदः, साम सामवेदः, अथर्वा अथर्ववेदः इति चत्वारः वेदाः सन्ति इति चतस्रः श्रुतयः सन्ति। ये चार वेद हैं। विश्व के सबसे प्राचीन ग्रंथ है ये चार वेद। सृष्टि के आरंभ में दुनिया जब बने तो ईश्वर ने सबसे पहले जो नॉलेज दिया, ज्ञान दिया, वो चार वेद थे। उसके बाद में उनके व्याख्या ग्रंथ अथवा इनके भाष्य ग्रंथ वगैरह आए। श्रुतयः चतस्रः सन्ति। तो श्रुतीनां भाषा किंचित अधिका भाषा, प्रौढ़ भाषा अस्ति। अतः तेषाम् आशयं, तेषाम् अभिप्रायं, श्रुतीनाम् आशयं तासाम् स्मृतयः प्रतिपादयन्ति। वेदानां ये प्रौढ़ अर्थाः सन्ति, थोड़े से ऊंची भाषा में जो है उनको आशय को स्पष्ट या हमारे लोक के अनुसार सरल भाषा में व्यवहार समझाने का कार्य स्मृतयः कुर्वन्ति। स्मृतयः तस्य वेदानाम् अभिप्रायं प्रतिपादयन्ति। यद्यपि बह्व्यः स्मृतयः सन्ति, संस्कृत साहित्ये केवलम एका स्मृतिः नास्ति, केवलम द्वे स्मृति नस्तः, किन्तु बह्व्यः स्मृतयः सन्ति। किन्तु तत्र तथापि तत्र मनुस्मृतिः इति एका, याज्ञवल्क्य स्मृतिः इति द्वितीया, द्वे स्मृति प्रसिद्धे स्तः। बहवः स्मृतिग्रन्थाः सन्ति, किन्तु तत्र प्रसिद्धाः स्मृतयः सन्ति। तासु द्वे स्मृति, मनुस्मृतिः याज्ञवल्क्य स्मृतिः च प्रसिद्धे स्तः। अत्र एकारांत स्त्रीलिंग शब्दः स्मृतिः, मनुस्मृतिः, याज्ञवल्क्य स्मृतिः इति शब्दः। मनुस्मृतिः, मनुस्मृति, मनुस्मृतयः, याज्ञवल्क्य स्मृतिः, याज्ञवल्क्य स्मृति, याज्ञवल्क्य स्मृतयः। यदा शब्दः आगच्छति तर्हि तस्य एकवचनं, द्विवचनं, बहुवचनं इति स्वयं एव अभ्यासः करणीयः। हाँ, बाला महोदया हस्तम् उन्नयति, किमपि वदति वा? डीवी बाला महोदया। अग्रे का पठति? अहं पठामि। पठतु। संस्कृतं पठित्वा जनाः सात्विकाः भवन्ति। अस्याः भाषायाः महत्त्वम्, उपयोगितां च दृष्ट्वा अस्माकं पूर्वजैः अस्याः
भाषायाः देवभाषा इति अपरं नाम विहितम्। संस्कृतं देवानां मानवानां च वाणी अस्ति। पुरा उभयोः वाण्यौ समाने आस्ताम्। पशूनां पक्षिणाम् अपि वाण्यः भवन्ति, परन्तु ताः वाण्यः मानवोच्चारित भाषावत् व्यक्ताः न भवन्ति। अतः ताः वाण्यः भाषा पदवाच्याः न सन्ति। पर्याप्तम् पर्याप्तम्। संस्कृतं पठित्वा कः लाभः अस्ति, किं कः प्रभावः कः परिणामः भवति इति वदति। यथा भवति अन्नं तथा भवति मनः। यथा भवति अन्नं तथा भवति मनः। एवमेव यथा वयं पठामः, यथा वयं शृणुमः, तथैव अस्माकं मनः भवति। अस्माकं अध्ययनस्य, अस्माकं श्रवणस्य मनसि प्रभावः बहु भवति। अतः संस्कृतं यदि वयं पठामः, संस्कृते निहितानां सात्विकग्रन्थानां वयम् अध्ययनं कुर्मः, आध्यात्मिकग्रन्थानां वयं स्वाध्यायं कुर्मः, तर्हि तस्य प्रभावः अपि व्यवहारे भवति। श्रीमद्भगवद्गीता, गीतां श्रुत्वा अर्जुनस्य मोहः नष्टः अभवत्। एवमेव अन्येषां शास्त्राणाम् अध्ययनेन अपि अस्माकं मनसि ये विकाराः सन्ति अथवा याः दुविधाः, ये संशयाः सन्ति, ते निवारिताः भवन्ति। रजोगुण तमोगुण इत्यपि तत्र प्रभावः दूरे भवति। संस्कृतं पठित्वा जनाः कीदृशाः भवन्ति? संस्कृतं पठित्वा जनाः सात्विकाः भवन्ति। किं पठित्वा जनाः सात्विकाः भवन्ति? संस्कृतं पठित्वा जनाः सात्विकाः भवन्ति। एतस्याः उपयोगिता अधिक अस्ति। अतः एतस्याः महत्त्वं दृष्ट्वा अस्याः भाषायाः, अस्याः अत्र किं प्रातिपदिकम्? अस्याः प्रातिपदिकं किम्? एतत् भवति। एतत् शब्दस्य का विभक्तिः? एषः। अस्याः कौन सी विभक्ति है? सोचिए थोड़ा सा। रेखा महोदय किं वदति? पंचमी षष्ठी। हाँ, कस्य शब्दस्य पंचमी षष्ठी? एतत् शब्दस्य षष्ठी विभक्ति का भवति? हाँ, अभी थोड़ी देर पहले मैंने एक शब्द बताया था आपको, इदम। एतत् शब्दस्य नास्ति, इदम शब्दस्य अस्ति। हाँ, स्त्रीलिंगे एकवचने प्रथमा विभक्ति इयं, प्रथमा एकवचने इयं, षष्ठी एकवचने अस्याः, पंचमी षष्ठी अस्याः। अस्याः भाषायाः महत्त्वं दृष्ट्वा, अस्याः भाषायाः उपयोगितां दृष्ट्वा, अस्याः भाषायाः महत्त्वम् उपयोगितां च दृष्ट्वा अस्माकं पूर्वजैः स्मरन्तु का विभक्ति किं वचनम् अनन्तरं पृच्छामि। अस्माकं पूर्वजैः अस्याः भाषायाः अपरं नाम विहितम्। अपरं नाम किं विहितं? देवभाषा इति अपरं नाम, द्वितीयं नाम स्थापितं, द्वितीयं नाम कृतं, द्वितीयं नामकरणं कृतं। संस्कृत भाषा इति एकं नाम, तस्याः एव भाषायाः द्वितीयं नाम अस्ति देवभाषा, सुरभाषा। यतोहि देवाः सात्विकाः भवन्ति, सत्वप्रिया भवन्ति। देवानां भाषा सात्विक भाषा, अस्याः उपयोगिता अस्ति, अस्याः महत्त्वं बहु अधिकम् अस्ति।
अतः एतस्याः भाषायाः देवभाषा इति द्वितीयं नामकरणं कृतम्। पूर्वजैः किं प्रातिपदिकं का विभक्तिः किं वचनम्? तृतीया पुल्लिंग तृतीया बहुवचन तृतीया बहुवचन पूर्वजः पूर्वं इति शब्द बहुवचन सर्वप्रथमं किं प्रातिपदिकम् अनन्तरं किमन्तः? पूर्वज पूर्वज शब्द शब्द प्रातिपदिकम पूर्वज प्रातिपदिकम्। किमन्तः शब्दः? अकारांत अकारांत पुल्लिंग शब्द अकारान्त पुल्लिंग। अधुना विभक्तिं वदन्तु अनन्तरं वचनं वदन्तु। तृतीया बहुवचन तृतीया विभक्तिः बहुवचनं। सम्यक्। पूर्वज शब्दः अकारान्तः पुल्लिङ्गः तृतीया विभक्ति बहुवचनम्। एवं परिचयं वदन्तु सर्वेषां शब्दानां। संस्कृतं देवानां वाणी अस्ति। देवाः संस्कृतभाषां वदन्ति। संस्कृतं मानवानाम् अपि वाणी अस्ति। संस्कृतं देवानां मानवानां च वाणी अस्ति। संस्कृतं देवानां मानवानां च का अस्ति? संस्कृतं देवानां मानवानां च वाणी अस्ति। संस्कृतं केषां केषां वाणी अस्ति? संस्कृतं देवानां मानवानां च वाणी अस्ति। वाणी अस्ति। का देवानां मानवानां च वाणी अस्ति? संस्कृतं देवानां मानवानां च वाणी अस्ति। वाणी अस्ति। अस्तु। मानवानाम् एतस्य पर्यायवाची शब्दं स्मरन्ति वा? मानवानां शब्दस्थाने पर्यायवाची शब्द मनुष्याणां मनुष्याणां जनानां मनुष्याणां मनुजानां मनुष्यः मनुष्यः मनुजः इति पर्यायवाची शब्द। देवानाम् इति शब्दस्य पर्यायवाची शब्दं स्मरन्ति वा? मनुष्य एतस्य मानव इति पर्यायवाची शब्दः सम्यक् सुराणाम्। अधुना एव अहम् उक्तवान् खलु सुरभाषा। तर्हि यदा वयं पठामः तर्हि पर्यायवाची शब्दैः अपि व्यवहारः करणीयः। व्यवहारः संस्कृतभाषया भवतु। अतः पर्यायवाची शब्दानां ज्ञानम् अभ्यासः अपि आवश्यकः। मानवः मनुष्यः मनुजः इति पर्यायवाची शब्दः। मनुजः इत्यपि शब्दः अस्ति। तथैव चैट् बॉक्स मध्ये पश्यन्तु, अहं स्थापयामि। देवः सुरः एवं सर्वनाम पर्यायवाची शब्दानामपि संरक्षणम् अभ्यासः आवश्यकः। संस्कृतं सुराणां मनुष्याणां च वाणी अस्ति। उत्तमम्। पुरा पुरा इति अव्ययम् अस्ति। पुरा किमस्ति? अव्ययपदम्। अव्ययपद विषये जानन्ति खलु? तस्य परिवर्तनं न भवति। त्वा प्रत्ययः ल्यप् प्रत्ययः वयं पठितवन्तः खलु। अपि च एवमेव पुरा इत्यपि शब्दः अव्ययशब्दः अस्ति। पुरा इत्युक्ते प्राचीनकाले। पुरा इत्युक्ते प्राचीनकाले उभयोः वाण्यौ समाने आस्ताम्। वाण्यौ समाने आस्ताम्। किं वचनं का विभक्तिः किं प्रातिपदिकम्? वाक् प्रातिपदिकं वाणी प्रातिपदिकम्। वाणी अथवा वाक् पूर्वं निश्चयं कुर्वन्तु। वाणी रूपं वदतु एकवारं। वाणी वाण्यः इकारान्त स्त्रीलिंग वाणी शब्दः। जागरूकतया वक्तव्यं। वाणी भेदः एवं न भवतु। वाणी वाण्यौ वाण्यः। अस्तु। वाण्यौ समाने आस्ताम्। एकवचने वाक्यं किं भवति? एतस्य वाक्यस्य एकवचनं यदि कुर्मः तर्हि किं एकवचनं भवति? पूर्णं वाक्यम् उभयोः इति पदं त्यजतु।
वाण्यौ समाने आस्ताम एक वचने वाणी समान समान आसीत् समाना आस्ताम् आसीत् आसीत् वाणी समाना आसीत् वाण्यौ एक वचने वाणी समाने एक वचनं किं भवति समाना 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 समाने समानाः वाणी समाना आस्ताम् आस्ताम् इत्यस्य एकवचनं किम् आसीत् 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 आस्ताम् इति एकवचने नास्ति अधुना मध्ये एकवारम् उक्तवन्तः आस्ताम् वाणी समाना आसीत् द्विवचनं वाण्यो समाने समाने आस्ताम् आस्ताम् बहुवचने बहुवचने वाण्यः समानाः समानाः आसन् आसन् सुन्दरम् एवं किमपि वाक्यं स्वीकुर्वन्तु मध्ये मध्ये तस्य एकवचनं द्विवचनं बहुवचनं एतत् सर्वं कार्यं मनसि चलतु तेन अस्माकं चिन्तनं संस्कृतयुक्तं भवति अत्र नूतनः शब्दः अस्ति उभयोः उभय इति प्रातिपदिकमस्ति किं प्रातिपदिकम् उभय उभय शब्दस्य अर्थः अस्ति भवन्तः पठितवन्तः स्युः उभय इति शब्दम् एकः मनुष्यः जले एकः प्राणी जले निवसति सः जलचरः यः भूमि उपरि चरति सः जीवति सः भूमिचरः अथवा भूचरः किन्तु यः जले तथा भूमि मध्ये चलति तस्य विषये उभयचरः इति प्रयोगः भवति वा आम् एकः जले निवसति आकाशे अपि निवसति उभयत्र निवसति उभय उभयत्र अत्र उभय शब्दस्य अर्थः अस्ति द्वौ उभय शब्दस्य अर्थः अस्ति द्वौ अन्यच्च सप्तमी द्विवचनं षष्ठी द्विवचनम् इति उभयत्र द्वयोः स्थानयोः उभयोः इति प्रयोगः भवति अत्र सप्तमी विभक्ति अस्ति खलु उभयोः वाण्यौ समाने आस्ताम् सत्यं खलु पंचमी षष्ठी द्विवचनं सप्तमी विभक्ति अथवा का विभक्ति उभयोः सप्तमी हाँ पहले दोनों में भाषाएं समान थी ऐसा या दोनों की भाषाएं प्राचीन काल में द्विवचन हाँ विभक्ति निर्धारः एवं करणीय पहले दोनों की भाषा समान थी अथवा दोनों में भाषा समान थी क्या वाक्य बनता है दोनों की भाषा दोनों की भाषा समान थे दोनों की मतलब किस किस की मानवानां देवानां मानवानां हाँ पूर्व वाक्यं पश्यामः देवानां मानवानां च मानवानां च वाणी अस्ति वाणी समाना अस्ति समाना आसीत् समाना अस्ति उभयोः वाण्यौ समाने आस्तं देवानां वाणी संस्कृतम् आसीत् मानवानां वाणी संस्कृतम् आसीत् तर्हि पुरा प्राचीन काले मनुष्याणां तथा देवानां वाणी मध्ये भेदः न आसीत् अधुना मानवानां वाणी प्रान्तीय भाषा अस्ति किन्तु देवानां वाणी संस्कृतम् अस्ति अधुना वयं किञ्चित् किञ्चित् संस्कृतं जानीमः किन्तु सामान्यं संस्कृतं सरल संस्कृतं जानीमः किन्तु सर्वे अपि न जानन्ति अतः मनुष्याणां भाषा भिन्ना अस्ति अन्यच्च देवानां भाषा भिन्ना अस्ति पशूनाम् अपि वाण्यः भवन्ति पक्षिणाम् अपि वाण्यः भवन्ति पशूनां पक्षिणाम् अपि वाण्यः भवन्ति वाणी इति केवलं मनुष्याणाम् एव वाणी अस्ति तथा न पशूनां पक्षीणाम् अपि वाण्यः भवन्ति किन्तु परन्तु ताः वाण्यः एकवचने किं भवति सा वाणी सा वाणी द्विवचने ते वाण्यौ बहुवचने ताः वाण्यः ताः वाण्यः इत्युक्ते काः वाण्यः पशूनां पक्षिणां पक्षिणां च वाण्यः
पशूनां पक्षिणां च वाण्यः, पशूनां वाण्यः पक्षिणां च वाण्यः मानवोच्चारित भाषावत्, मानव उच्चारित, मानवः उच्चारणं कुर्वन्ति तथा मानव उच्चारित भाषावत्, भाषावत् इत्युक्ते समाना, मनुष्याणां यह उच्चारण भाषा अस्ति, उच्चारिता भाषा अस्ति, तेन तुल्या, तेन समाना, तस्य सदृशा न भवति, न भवन्ति, न भवन्ति। मानवोच्चारित भाषाः व्यक्ताः भवन्ति, अहं वदामि तत् भवन्तः शृण्वन्ति, अवगच्छन्ति, भवन्तः अवगच्छन्ति, अन्ये सर्वे अपि अवगच्छन्ति। किमर्थम्? एषा भाषा व्यक्ता अस्ति, स्पष्टा अस्ति। किन्तु पशूनां भाषा, यदि धेनुः वदति तर्हि यः तस्य पालकः अस्ति सः कदाचित् अभ्यासेन अनुभवेन च ज्ञातुं शक्नोति, किन्तु वयं सर्वे तस्य पशोः भाषाम् अवगन्तुं न शक्नुमः। सः यद् वदति तत् अव्यक्तं भवति। अतः ताः वाण्यः पशूनां पक्षिणां च वाण्यः मनुष्य भाषा तुल्या, मानव उच्चारित भाषा तुल्या व्यक्ताः न भवन्ति, स्पष्टाः न भवन्ति। वाणी व्यक्ता न भवति, वाण्यौ व्यक्ते न भवतः, वाण्यः व्यक्ताः न भवन्ति। अतः ताः वाण्यः भाषा पदवाच्याः न सन्ति, ताः भाषाः स्पष्टाः न सन्ति, व्यक्ताः न सन्ति। अतः तां भाषां भाषा इति न वदामः। मनुष्याणां भाषा अस्ति किन्तु पशूनां भाषा न, पशूनां वाणी। भाषा किसको कहते हैं? भाषा शब्द संस्कृत भाषा की एक क्रियापद है, धातु है। भाष व्यक्तायाम वाची, भाषा उसको कहते हैं जो व्यक्त भाषा हो, व्यक्त वाणी हो, स्पष्ट वाणी हो, जिसको डिकोड किया जा सके, समझा जा सके आसानी से, सरलता से, उसको कहते हैं भाषा। भाष ये क्रियापद है, किस अर्थ में? व्यक्तायाम वाची, व्यक्तायाम वाण्याम, व्यक्त वाणी जो है उसको भाषा कहते हैं। बाकी सबको भाषा नहीं कह सकते। किंतु पशूनां भाषा, पक्षिणां भाषा, भाषा नास्ति। उसको भी कभी कभी व्यवहार से हम कह देते हैं इनकी भाषा, पर वस्तुतः भाषा का मतलब होता है जो व्यक्त होती है, स्पष्ट होती है, कोई भी समझ सके। हाँ, अग्रे कः पठति एतत्? अग्रिम परिच्छेदं कः पठति? अहं पठामि महोदय। शिल्पा। हाँ, शिल्पा महोदया पठतु। शब्दराशिः भाषायाः तनुः भवति। संस्कृतभाषायाः शब्दसमृद्धिः तस्याः तनुम् अलङ्करोति। प्रीतिः, स्नेहः, आशा, तृष्णा, आसक्तिः इत्येताः संसारे रज्जवः भवन्ति। संस्कृतभाषा निबद्धस्य दर्शनशास्त्रस्य ज्ञानेन सा रज्जुः शिथिला भवति। भगवद्भक्तिः च अत्र सहायं करोति। संस्कृतवाङ्मये चतुर्दशानां भुवनानाम् उल्लेखः अस्ति। वयं यस्मिन् लोके निवसामः तस्य नाम भूः अस्ति। अस्माकं संस्कृतौ सर्वाः भूवः कुटुम्बरूपाः भवन्ति। वसुधैव कुटुम्बकम् इति अस्माकं संस्कृतेः बीजम् अस्ति। जन्मभूमिः अस्माकं कृते देवतावत् पूज्या वन्दनीया च भवति। अतएव जननी जन्मभूमिश्च स्वर्गादपि गरीयसी इति उक्तिः बहुमान्या वर्तते। सुंदरम, पर्याप्तम, बहु उत्तम। शब्दराशिः, शब्दराशिः स्थूलाक्षरेण लिखितम् अस्ति, तर्हि एषः पाठ्यबिन्दुः अस्ति अथवा न? आम् आचार्य।
शब्दराशि कीदृशः शब्दः, किमन्तः शब्दः, का विभक्ति? ह्रस्व इकारान्त इकारान्त स्त्रीलिंग स्त्रीलिंग शब्दः राशि। लिंग प्रथमा विभक्ति शब्दराशि एकवचनम्। प्रथमा हाँ। विभक्ति उत्तमं। शब्द राशि ह्रस्व इकारान्त स्त्रीलिंग प्रथमा विभक्ति एकवचनम्। हाँ, अधुना तो अहं संकेतं कृतवान्। शब्द राशिः स्थूलाक्षरेण लिखितः अस्ति, अतः पाठ्यबिन्दुः अस्ति, किन्तु अग्रे एवं वक्तुम् आवश्यकता भवति वा अन्येषां शब्दानां कृते? न महोदय, संकेतस्य आवश्यकता भवति वा? आवश्यकता हाँ। नास्ति। स्थूलाक्षरेण लिखितम् अस्ति, तदेव संकेतरूपम् अस्ति, सः एव संकेतः अस्ति। अस्तु, शब्दराशि इति प्रातिपदिकम् अस्ति। प्रथमा विभक्तिः एकवचनं, द्विवचनं, बहुवचनं किं भवति? कः वदति? अहं वदामि। आकृतिः वा? आकृतिः? अस्तु, अक्षय महोदय वदतु। आम्। शब्दराशिः, शब्दराशि, शब्दराशयः। सुंदर। शब्दराशिः, शब्दराशि, शब्दराशयः। ओंकार अर्चना महोदय, अवगमनं भवति खलु? समझ में आ रहा ना ये टॉपिक? आम अथवा न? संदेश मध्ये आम् आचार्य। एवमेव पूर्वपाठः आसीत्, तत्र पुल्लिङ्ग् शब्दाः आसन्, अत्र स्त्रीलिङ्ग् शब्दाः सन्ति। केवलं ध्याने स्थापयतु, कः शब्दः पुल्लिङ्गे अस्ति, कः स्त्रीलिङ्गे। शब्दराशिः भाषायाः, भाषायाः इति किं पदम्? षष्ठी विभक्ति एकवचन। एकवचनं पूर्णं परिचयं भाषा। कः वदति? आकारान्त भाषा शब्दस्य षष्ठी विभक्ति एकवचनम्। सुन्दर। स्त्रीलिङ्ग एकवचनं, द्विवचनं, बहुवचनं कः वक्तुं शक्नोति? ओंकारः वदति वा? भाषा शब्दस्य षष्ठी एकवचनं, द्विवचनं, बहुवचनं। सर एक वचन। हाँ, तो एक वचन, द्विवचन और बहुवचन बता सकते हैं आप? क्या क्या बनता है एक वचन में, द्विवचन में क्या बनता है और बहुवचन में क्या? सर किसका? भाषा षष्ठी विभक्ति के रूप। भाषायाः, हम्म, भाषायोः, भाषाणां। सुंदर। भाषायाः, भाषयोः, द्विवचनं, भाषयोः, भाषाणां। तर्हि शब्दराशिः, शब्दराशि के शब्द समूहः, शब्दस्य राशि, शब्द का जो ढेर है अथवा शब्द का जो कोश है। शब्द राशि को आप दूसरे शब्दों में शब्द कोश कह सकते हैं। शब्दों का जो संग्रह है, संग्रहः सः भाषायाः तनुः भवति। तनुः इत्युक्ते किं, कः वदति? शरीरः। हाँ, यथा अस्माकं शरीरमस्ति, यदि हस्तः नास्ति तर्हि तत् शरीरं पूर्णं नास्ति। पादः नास्ति, शिरः नास्ति, एतानि अङ्गानि सन्ति। एतानि अङ्गानि एव मिलित्वा शरीरं भवति। एवमेव इकारान्त, उकारान्त, ऋकारान्त इति सर्वे शब्दाः मिलित्वा एव भाषा भवति, भाषायाः निर्माणं भवति। तर्हि शब्दराशिः अजन्त पुल्लिङ्गाः शब्दाः, अजन्त स्त्रीलिङ्गाः शब्दाः, अजन्त नपुंसकलिंगाः शब्दाः। ये तीन प्रकार के अजंत शब्द, पुल्लिंग, स्त्रीलिंग और नपुंसकलिंग। एवमेव हलंत शब्दाः त्रिविधाः। हलंत पुल्लिंग शब्दाः, हलंत स्त्रीलिंग शब्दाः, हलंत नपुंसकलिंग शब्दाः। एते सर्वे मिलित्वा एव भाषायाः तनुः भवति, भाषायाः शरीरं भवति। तनुः इत्युक्ते शरीरम्। उकारान्त स्त्रीलिंग शब्दः अस्ति। शब्द संग्रहः भाषायाः शरीरम् अस्ति, शरीरं भवति। संस्कृत भाषायाः शब्द समृद्धिः तस्याः तनुम् अलङ्करोति। शब्द समृद्धिः, शब्द समृद्धिः इत्युक्ते किम्? शब्द संचयः, संग्रह, शब्द संग्रह, शब्द संग्रह अथवा शब्द वैभवः, समृद्धि। जैसे हम समाज में होते तो आर्थिक दृष्टि से समृद्धि देखते हैं, कोई प्रतिष्ठा की दृष्टि से समृद्ध होता है,
ऐसे ही भाषा जो है किससे समृद्ध होती है? उसके शब्दों से। तो शब्दों की समृद्धि जितनी अधिक होगी, आंग्ल भाषायाः शब्दानां यदि वयं प्रामाणिक रूपेण संख्यां गणयामः तर्हि ऑक्सफोर्ड इति शब्दकोशः प्रामाणिकः भवति। ऑक्सफोर्ड की सूची के हिसाब से हम संस्कृत अंग्रेजी भाषा में कुल कितने शब्द है हम देख के समझ सकते हैं। अभी वर्तमान में तो काफी शब्द प्रतिवर्ष बहुत सारे शब्दों को ऐड करते हैं। आपने देखा होगा लाठी शब्द संस्कृत में क्षम्यतां अंग्रेजी भाषा में नहीं है लाठी शब्द, लेकिन आपको लाठी चार्ज शब्द इंग्लिश के शब्दकोश में मिलेगा, क्योंकि उस वर्ष में जो शब्द ज्यादा प्रयोग होता है ऐसे 10-20 या कुछ शब्दों का चयन करके वो उनके शब्दकोश को समृद्ध करते हैं। फिर भी अंग्रेजी भाषा का शब्दकोश एक सीमित है। ऐसे ही हिंदी भाषा, मराठी भाषा, गुजराती भाषा, प्रत्येक प्रांतीय भाषाओं का शब्द संख्या एक निश्चित होती है। किंतु यदि वयं संस्कृतस्य शब्दकोशं पश्यामः तर्हि सर्वाभ्यः भाषाभ्यः अधिकः शब्दराशिः अस्ति, अधिका शब्द समृद्धिः अस्ति, अधिका शब्द राशि अस्ति। अधिकः अथवा अधिका? अधिकः शब्द राशि अथवा अधिका शब्द राशि? अधिका। अहं दोषं कृतवान्, अधिकः शब्द राशि इति दोषः। अधिका शब्द राशिः, अधिका शब्द समृद्धिः। तर्हि संस्कृत भाषायाः शब्द राशिः बहु अधिका अस्ति, अतः एषा भाषा शब्द समृद्धा अस्ति। एतस्याः शब्द समृद्धिः तस्याः शरीरम अलंकरोति, सुशोभयति। हम शरीर के शोभा बढ़ाने के लिए क्या करते हैं? आभूषण पहनते हैं, नए अच्छे वस्त्र पहनते हैं, अपने बालों की केश सज्जा करते हैं और कुछ सौंदर्य प्रसाधनों का उपयोग करते हैं सुंदर दिखने के लिए, अलंकार करने के लिए। किंतु शब्द भाषायाः समृद्धिः कथं भवति? शब्द समृद्धि द्वारा। तस्याः भाषायाः शब्दकोशः अधिकः समृद्धः अस्ति, तर्हि सा भाषा अधिक अलंकृता भाषा भवति। प्रीतिः, स्नेहः, आशा, तृष्णा, आसक्तिः इत्येताः संसारे रज्जवः भवन्ति। रज्जवः किं प्रातिपदिकं, का विभक्तिः, किं वचनं, किं लिंगम्? रज्जु शब्दस्य उकारान् स्त्रीलिंग शब्दस्य रज्जु स्त्रीलिंग शब्दस्य रज्जु रज्जवः रज्जु रज्जु रज्जवः रज्जुः रज्जु रज्जवः शब्द। हाँ, तर्हि रज्जवः प्रथमा विभक्ति बहुवचनं। सुन्दरं। रज्जुः इत्युक्ते किम्? रस्सी बंधन, रस्सी बांधने के जो काम आती है, रस्सी रज्जु। तो संसारे काः रज्जवः सन्ति? संसारे आशा तृष्णा प्रीतिः स्नेहः आशा तृष्णा आसक्तिः इत्येताः रज्जवः भवन्ति। सुन्दरं। प्रीतिः, प्रीतिः स्नेहः प्रेम, आशा तृष्णा आसक्तिः इत्येताः संसारे रज्जुः रज्जुरूपाः सन्ति, रज्जवः सन्ति। रज्जवः इत्युक्ते एतैः बन्धनं भवति। प्रीतिः अस्ति तर्हि बन्धनं भवति, स्नेहः अधिकः अस्ति तर्हि बन्धनं भवति, आशा अत्यधिका अस्ति तर्हि, तृष्णा अत्यधिका अस्ति तर्हि, आसक्तिः अत्यधिका अस्ति तर्हि किं भवति? बन्धनं भवति। एताः सर्वाः संसारे बन्धनकारकाः रज्जवः सन्ति। किन्तु संस्कृत भाषा निबद्धस्य, संस्कृत भाषायां निबद्ध रचितस्य, निबद्धः इत्युक्ते रचितः, संस्कृत भाषा रचितस्य, संस्कृत भाषायां रचितस्य अथवा संस्कृत भाषया रचितस्य, तृतीया विभक्ति, संस्कृत भाषया रचितस्य दर्शनशास्त्रस्य ज्ञानेन, दर्शनशास्त्रस्य ज्ञानेन सा रज्जुः शिथिला भवति। शिथिला इत्युक्ते लूज, शांत, ढीला। शिथिल यानी ढीला।
बंधन थोड़ा कमजोर होता है, शांत होता है। यदि वयं दर्शनशास्त्राणाम् अध्ययनं कुर्मः तर्हि प्रीतिः तु भवति, किन्तु सात्विकी प्रीतिः भवति। तत् बन्धनकारिका प्रीतिः न भवति। स्नेहः भवति किन्तु बन्धनकारकः कष्टकारकः स्नेहः न भवति। आशा, तृष्णा, आसक्तिः इत्येताः बन्धनकारिकाः याः गतिविधयः सन्ति, ये गतिविधयः सन्ति, याः ये व्यवहाराः सन्ति, ते सर्वे शिथिला भवन्ति, तेषां धीरे शनैः शनैः समाधानं भवति। किमर्थम् एषा रज्जु शिथिला भवति? भगवद्भक्तिः च अत्र साहाय्यं करोति। एतेषु ग्रन्थेषु तत्त्वज्ञानम् अस्ति, दर्शनशास्त्रेषु वास्तविकं ज्ञानम् अस्ति। स्नेहः आवश्यकः, किन्तु कीदृशः, कथं, कियत् मात्रायाम्, आशा तृष्णा यदि अस्ति तर्हि कथं व्यवहारः करणीयः इति तत्त्वज्ञानं शास्त्रेषु अस्ति। तेषाम् अध्ययनेन, तेषाम् आचरणेन च एषा रज्जुः शिथिला भवति। इतोपि भगवद्भक्तिः अत्र रज्जोः अथवा रज्ज्वाः शिथिलीकरणे सहायतां करोति, साहाय्यं करोति। देख लीजिए एक बार सहाय शब्द कैसे लिखा हुआ है, साहाय्यम, अथवा पर्यायवाची शब्द अस्ति सहायता। सहाय्यम् इति शब्दः नास्ति। भगवद्भक्तिः अपि सहायतां करोति, तेन अपि एषा रज्जुः शिथिला भवति। संस्कृतवाङ्मये भुवनानाम् उल्लेखः अस्ति। बहवः भुवनाः, बहूनि भुवनानि सन्ति। भुवनम् इत्युक्ते लोकः। संस्कृतवाङ्मये बहूनां लोकानां, बहूनां निवासस्थानानां वर्णनम् अस्ति, उल्लेखः अस्ति। तेषां भुवनानां संख्या अस्ति 14। अतः किमस्ति? संस्कृतवाङ्मये 14 भुवनानाम् उल्लेखः अस्ति। संस्कृतवाङ्मये कति भुवनानाम् उल्लेखः अस्ति? संस्कृतवाङ्मये 14 भुवनानाम् उल्लेखः अस्ति। हाँ, 14 भुवना, पृथ्वी लोकः, सूर्यलोकः इति भुवनम्, अंतरिक्षलोकः इति भुवनं। तेषां भिन्न भिन्नानि नामानि सन्ति, वयम् अग्रे पश्यामः। एक क्षणं, क्षम्यताम्। क्षम्यताम्। संस्कृतवाङ्मये 14 भुवनानाम् एकस्य भुवनस्य न, द्वयोः भुवनयोः उल्लेखः अस्ति न, त्रयाणां, चतुर्णां, पञ्चानां वा 10 उल्लेखः अस्ति न। कति भुवनानाम् उल्लेखः अस्ति? 14। 11, 12, 13, 14, 14 भुवनानाम् उल्लेखः अस्ति। इत्युक्ते संसारे 14 भुवनानि सन्ति। कति भुवनानि सन्ति? 14 भुवनानि सन्ति। 14 भुवनानि सन्ति इति उल्लेखः संस्कृतवाङ्मये, वाङ्मय इत्युक्ते साहित्यं, संस्कृतशास्त्रेषु, संस्कृतग्रन्थेषु अस्ति। तत्र वयं यस्मिन् भुवने निवसामः, भुवनम् इत्युक्ते लोकः, वयं यस्मिन् भुवने, यस्मिन् लोके निवसामः तस्य नाम भूः अस्ति। वयं कस्मिन् लोके निवसामः? वयं भूलोके, भूः नामे निवासं वयं भूलोके निवसामः। वयं कस्मिन् लोके निवसामः? वयं भूलोके निवसामः। हाँ, अस्माकं भूः इति ऊकारान् कुत्र निवसामः? भूलोके। अस्माकं संस्कृतौ,
अस्माकं लोकः अधिकः अस्ति, अन्येषां भिन्नः अस्ति, तथा भेदः नास्ति। अस्माकं संस्कृतौ सर्वाः भुवः कुटुम्बरूपाः सन्ति। भूलोकः, भुवर्लोकः, स्वर्लोकः एवं भिन्न भिन्नाः ये लोकाः सन्ति सर्वे अपि कुटुम्बरूपाः सन्ति। परिवारे यथा एकः पिता भवति, माता भवति, पुत्रः भवति, पुत्री भवति, भ्राता भवति, भगिनी भवति, सर्वे मिलित्वा कुटुम्बम् इति भवति। एवमेव पृथ्वी इति एकं कुटुम्बं नास्ति, सर्वाणि भुवनानि मिलित्वा कुटुम्बनिर्माणं भवति। सूर्यः, चन्द्रः इत्यादि सर्वे अपि एतस्य परिवारस्य एव सदस्याः सन्ति। अतः वसुधैव कुटुम्बकम्, वसुधैव कुटुम्बकम् इति अस्माकं संस्कृतेः बीजम् अस्ति। अस्माकं संस्कृतेः बीजं किम् अस्ति? अस्माकं संस्कृते वसुधैव कुटुम्बकं बीजम् अस्ति। वसुधैव कुटुम्बकम् इति अस्माकं संस्कृतेः बीजम् अस्ति। वसुधैव चैट बॉक्स मध्ये अहं स्थापयामि। वसुधा एव कुटुम्बकम्, कुटुम्बम् अस्ति, परिवारः अस्ति। वसुधा एव सम्पूर्णा वसुधा, सम्पूर्णा वसुधा, सम्पूर्णा पृथ्वी एव एकः परिवारः अस्ति, एकं कुटुम्बम् अस्ति। कुटुम्बम् इति शब्दः अस्ति, तस्यैव पर्यायः अस्ति कुटुम्बकम्। जन्मभूमिः अस्माकं कृते पूज्या अस्ति। जन्मभूमिः अस्माकं कृते वन्दनीया अस्ति। जन्मभूमिः अस्माकं कृते कथं वन्दनीया पूजनीया च भवति? जन्मभूमिः अस्माकं कृते देवतावत् पूज्या वन्दनीया च भवति। हाँ, यथा वयं देवानां पूजां कुर्मः, देवतानां पूजनं कुर्मः, वन्दनं कुर्मः, तथैव देवतावत्, वत् इत्युक्ते समाना, तुल्या, देवतावत् पूज्या भवति। जन्मभूमि देवतावत् वंदनीया भवति। जितना सम्मान, जितना आदर हम देवताओं का करते हैं, दिव्य शक्ति देवों का या भगवान का करते हैं, उतना का उक्ति ही बहुमान्या अस्ति। जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। जननी स्वर्गादपि गरीयसी। गरीयसी इत्युक्ते श्रेष्ठा अस्ति, उत्तमा अस्ति। स्वर्गः श्रेष्ठः, स्वर्गस्य कामना सर्वेषां भवति, किन्तु जननी स्वर्गात् अपि श्रेष्ठा अस्ति। जन्मभूमिः स्वर्गः श्रेष्ठः, किन्तु जन्मभूमिः स्वर्गात् अपि अधिका श्रेष्ठा अस्ति। जननी जन्मभूमिश्च द्वे अपि स्वर्गादपि गरीयसी। श्रेष्ठे स्तः। गरीयसी इति दीर्घ ईकारांत शब्दः। गरीयसी, गरीयस्यौ, गरीयस्यः। यहाँ द्विवचन भी हो सकता था। जननी जन्मभूमिश्च स्वर्गादपि गरीयस्यौ स्तः। ठीक है, लेकिन यहाँ पर च लगाया है, तो च लगाने के बाद एक वचन का भी प्रयोग व्यवहारिक है। एषा उक्तिः इति उक्तिः बहुमान्या वर्तते। बहु अधिकं मान्या, मानिता अस्ति। एताम् उक्तिं भवन्तः अपि पूर्वं श्रुतवन्तः स्युः। बहु प्रसिद्धा अस्ति, बहु आदरेण वयं वदामः। सर्वे अपि एतां सूक्तिं, एताम् उक्तिं बहु आदररूपेण वदन्ति, स्वीकुर्वन्ति। अन्तिमं परिच्छेदं कः पठति? अर्चना महोदया, भवती पठति वा? आम् आचार्य। कृपया। अस्तु। संस्कृतं भारतीय संस्कृतेः पोषकम् अस्ति।
संस्कृतं संस्कृतिः च भारतस्य अस्तित्वं महत्त्वं च दृढयतः अतएव सुष्ठु खलु उच्यते भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा इति। सुंदरम। संस्कृतं भारतीय संस्कृतेः पोषकम् अस्ति। वयं पूर्वं दृष्टवन्तः संस्कृतं सर्वासां भाषाणां जननी अस्ति। या माता भवति, जननी भवति, सा पुत्राणां पुत्रीणां च पोषणं करोति, कदापि शोषणं न करोति, विकासं करोति, विनाशं न करोति। अतः बहुधा भाषा विषये विवादः भवति। संस्कृतं श्रेष्ठा किमर्थं, संस्कृतं श्रेष्ठा नास्ति, संस्कृतं भिन्न भिन्न तथ्यानि, कदाचित् नकारात्मक तथ्यानि अपि वयं शृणुमः समाजे। ते सम्यक् न जानन्ति, संस्कृत विषये पठितवन्तः न सन्ति, अथवा तेषां ज्ञानं बहु अल्पम् अस्ति। संस्कृत शास्त्राणां ते अध्ययनं न कृतवन्तः, केवलं श्रुत्वा एव ते तथा वदन्ति, किन्तु वस्तुस्थितिः तथा नास्ति। संस्कृतं सर्वासां भाषाणां जननी अस्ति, पालिका अस्ति, पोषिका अस्ति, पोषणं करोति, पालनं करोति। संस्कृतं भारतीय संस्कृतेः अपि पोषकम् अस्ति। संस्कृतं विना भारतीय संस्कृतेः कल्पना न संभवति। भारतीय संस्कृतिः यदि अस्माकं कृते आवश्यकी अस्ति, तर्हि संस्कृतस्य रक्षणम् आवश्यकम् अस्ति। संस्कृतस्य माध्यमेन एव सा संस्कृतिः स्थिरा अस्ति, दृढ़ा अस्ति। संस्कृतं संस्कृतिः च, संस्कृतिः संस्कृत माध्यमेन तिष्ठति, रक्षिता भवति। अपि च भारतदेशः संस्कृतेन, संस्कृतिद्वारा च महत्वपूर्णः अस्ति। देशेभ्यः विदेशेभ्यः अत्र जनाः केवलम् अस्माकं साहित्यं पठितुं, संस्कृतवाङ्मयं पठितुम्, अत्रत्याः विद्याः अध्येतुं च आगच्छन्ति स्म। संस्कृतं भारतीय संस्कृतेः पोषकमस्ति, पुनः संस्कृतं संस्कृतिः च मिलित्वा भारतस्य अस्तित्वं दृढयतः, भारतस्य महत्त्वं दृढयतः, दृढयति, दृढयतः, दृढयन्ति। संस्कृतं भारतस्य अस्तित्वं महत्त्वं च दृढयति। संस्कृतिः अपि भारतस्य महत्त्वं अस्तित्वं च दृढयति। द्वे अपि मिलित्वा संस्कृतं संस्कृतिः च भारतस्य अस्तित्वं महत्त्वं च दृढयतः। दृढयति इत्युक्ते दृढ़ं करोति, मजबूत करते हैं, सुदृढ़ बनाते हैं। अतएव सुष्ठु खलु उच्यते। सुष्ठु इत्युक्ते ठीक, खलु यानी ही, ठीक ही कहा है, सही ही कहा है। इसलिए ठीक ही किसी ने कहा, ये जो वाक्य कहा है वो बिल्कुल सही कहा है, सटीक कहा है। क्या किं वाक्यमस्ति तत्? भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा। एकं सुभाषितमस्ति, तस्य अर्धांशः अस्ति एषः। भारतस्य प्रतिष्ठे, स्थूलाक्षरेण लिखितमस्ति, आकारान्त स्त्रीलिंग शब्दः। द्वि इति संख्यावाचक शब्दः, तस्य द्वे इति द्विवचन रूपं, प्रथमा विभक्ति द्विवचनं। भारतस्य द्वे प्रतिष्ठे स्तः। के संस्कृतम् इत्युक्ते संस्कृत भाषा, संस्कृतिस्तथा, संस्कृतिः तथा, च इति प्रयोगः अन्ते भवति। संस्कृतं संस्कृतिः च इति भारतस्य द्वे प्रतिष्ठे स्तः। तथा शब्दस्य प्रयोगः अपि तादृशः एव अत्र अस्ति। भारतस्य द्वे प्रतिष्ठे स्तः, द्वे गौरवभूते स्तः। एकं संस्कृतं, द्वितीयं संस्कृतिः। अत्र पाठः सम्पन्नः भवति। सर्वेषाम् अवगमनम् अभवत् वा? आम्। अवगमने क्लेशः, कष्टं किमपि न नास्ति। कोऽपि कठिनः शब्दः, अपरिचितः शब्दः वा? न। महोदय, हाँ महोदय। आम्। साहाय्यं किमर्थम् उपयोगं करोति? सहायता इति पर्यायवाची शब्द। ये दोनों सहायता करते हैं। सहायता इति शब्द से पर्यायवाची।
भवती म्यूट करोतु। आम् सहायता साहाय्यम् अहं चैट बॉक्स मध्ये स्थापयामि, पश्यन्तु तत्र पर्यायवाची शब्द अस्ति सहायता, इसमें स ह्रस्व है, हा दीर्घ, सहायता। और साहाय्यम में सा हा और डबल य है। सहाय्यम लिखेंगे सहाय्यम तो वो गलत हो जाएगा, भाषा की दृष्टि से गलत है, तो सहाय्यम नहीं लिखना है, सहाय्यम मास्तु। जो अभी बाद में भेजा वो नहीं लिखते, भाषा की दृष्टि से वो सही नहीं है। अवधेयम, ध्यानं कुर्वन्तु, अवधानं कुर्वन्तु। किम वर्षम इति शब्दः, वर्ष यर इति कृते तो अस्ति एव, किन्तु अत्र सः अर्थः नास्ति। वर्षम इत्युक्ते देशः, राष्ट्रम्, और भारतवर्षम इत्युक्ते भारत देशः। सुभाषितानि सन्ति, कः पठति एतानि सुभाषितानि, कः पठति? कोऽपि नास्ति? मम ध्वनिः आगच्छति? हा, दीपावली महोदय करोतु प्रयत्नम्। आम्, संस्कृतं नाम दैवी वाक्, वसुधैव कुटुम्बकम्, जननी जन्मभूमिश्च स्वर्गादपि गरीयसी, भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा। सुन्दरम्। अन्तिमम् प्रथमं वाक्यमस्ति संस्कृतं नाम दैवी वाक्। संस्कृतं का अस्ति? नाम इत्युक्ते संस्कृतम् इत्युक्ते दैवी वाक्, अथवा संस्कृतं नाम दैवी वाणी अस्ति। वाक् इत्युक्ते वाणी, पर्यायवाची शब्द अस्ति। वाणी शब्दस्य पर्यायवाची वाक्। एतस्य विषये वयं हलन्त स्त्रीलिंग शब्दानां पाठे पठिष्यामः अधिकम्। संस्कृतम नाम दैवी वाणी, संस्कृत नाम की दैवी वाणी है, देव भाषा है इति अर्थः। वसुधैव कुटुम्बकम्, संपूर्णा वसुधा, वसुधा एव कुटुम्बम् अस्ति। मम माता पिता भ्राता बन्धु एतावत् कुटुम्बम् अस्ति एव, किन्तु तावत् एव कुटुम्बं नास्ति, इतोपि अधिकं कुटुम्बम् अस्ति। संपूर्णा वसुधा एव कुटुम्बकम्। जननी जन्मभूमिश्च स्वर्गादपि, स्वर्गात् अपि शब्दद्वयम् अस्ति। अत्र अहं चैट बॉक्स मध्ये लिखित्वा स्थापयामि। जन्मभूमिः च, जन्मभूमिश्च स्वर्गात् अधिकम् अपि, स्वर्गादपि, स्वर्गात् पंचमी एकवचनम्। एतस्य अर्थमपि अहम् उपरि उक्तवान् एव अस्मि। भारतस्य द्वे प्रतिष्ठे, संस्कृतं संस्कृतिस्तथा, एतस्य अपि अर्थं वयं पठितवन्तः, अतः पुनरावर्तनं न करोमि। अन्तिमं सुभाषितमस्ति, तत्र भारतं किम् अस्ति, भारतदेशः कुत्र अस्ति, तस्याः सन्ततिः, तत्रत्याः प्रजाः केन नाम्ना प्रसिद्धा इति वयं पठामः। वदामः सर्वे। उत्तरं यत् समुद्रस्य, उत्तरं यत् समुद्रस्य, उत्तरं यत् समुद्रस्य, उत्तरं यत् समुद्रस्य, हिमाद्रेश्चैव दक्षिणं, हिमाद्रेश्चैव दक्षिणं, हिमाद्रेश्चैव दक्षिणं, हिमाद्रेश्चैव दक्षिणं, हिमाद्रेः चैव, हिमाद्रेश्चैव दक्षिणम्। हाँ, अग्रे अस्ति वर्षं तद् भारतं नाम, वर्षं तद् भारतं नाम, वर्षं तद् भारतं नाम, वर्षं तद् भारतं नाम, वर्षम् इत्युक्ते देशः, राष्ट्रं, तद् भारतं नाम राष्ट्रं। किं भारतं नाम राष्ट्रं?
समुद्रस्य यत् उत्तरम् अस्ति, हिमाद्रेः इत्युक्ते हिमालयस्य यत् दक्षिणं, हिमालयस्य दक्षिणभागे अस्ति, तथा हिन्दमहासागरस्य अरब महासागरस्य एतस्य उत्तरम्, अधः यः दक्षिणभागे समुद्रः अस्ति तस्मात् यः उत्तरभागे अस्ति, उपरि अस्ति, तद् वर्षं तद् राष्ट्रम् अथवा सः देशः भारतं नाम, तस्य नाम किमस्ति? भारतम्। तत्र यत्र सन्ततिः, यत्र निवासं करोति प्रजा, सा प्रजा अथवा ताः प्रजाः भारती। वर्षं तद् भारतं नाम, वर्षं तद् भारतं नाम भारती यत्र सन्ततिः, भारती यत्र सन्ततिः उत्तरं यत् समुद्रस्य हिमाद्रेश्चैव दक्षिणं, वर्षं तद् भारतं नाम भारती यत्र सन्ततिः। उत्तरं यत् समुद्रस्य हिमाद्रेश्चैव दक्षिणं, वर्षं भारतं नाम भारती यत्र सन्ततिः। भारती यत्र सन्ततिः। सुंदरम, बहुतम। एतानि सुभाषितानि भवन्तः स्मरन्तु। ये सुभाषित याद कीजिएगा, सभी को याद करने हैं। परीक्षायां पृच्छामि, अत्र श्वः वर्गे अपि अहं पृच्छामि। अभ्यासः अस्ति संस्कृत भाषा भारतीय भाषाणां रिक्तस्थानम् अस्ति, रिक्तस्थानस्य पूर्तिं कुर्वन्तु। कर्तुं शक्नुवन्ति खलु पाठानुसारम्? अस्तु। के द्वे स्मृति प्रसिद्धे स्तः, द्वितीयः प्रश्नः अस्ति, अधोलिखित प्रश्नानाम् उत्तरं लिखत, उत्तराणि लिखत। के द्वे स्मृति प्रसिद्धे स्तः? मनुस्मृति, याज्ञवल्क्य स्मृति च प्रसिद्धे स्तः। हाँ, मनुस्मृतिः याज्ञवल्क्य स्मृतिः च इति द्वे स्मृति प्रसिद्धे स्तः। सुंदरम। चतुर्दशसु भुवनेषु के द्वे भुवौ प्रसिद्धे स्तः। हाँ, एतस्य वर्णनं पूर्णम् अत्र उपरि आगतम् अस्ति वा? न। भूलोकः भुवलोकः इति द्वे भुवौ प्रसिद्धे स्तः। पृथ्वीलोकः। एतस्य उत्तरं भवन्तः परिशिष्टं पुस्तके अपि द्रष्टुं शक्नुवन्ति। काः संसारे रज्जवः भवन्ति? प्रीतिः, स्नेहः, येषाः संसारे रज्जवः भवन्ति। हाँ, प्रीतिः, स्नेहः, आशा, आसक्ति इत्येताः संसारे रज्जवः भवन्ति। अस्माकं संस्कृतेः बीजं किमस्ति? वसुधैव कुटुम्बकम् इति अस्माकं संस्कृतेः बीजमस्ति। वसुधैव कुटुम्बकं, वसुधा एव इति, वसुधैव कुटुम्बकम् इति अस्माकं संस्कृतेः बीजम् अस्ति। उपरि एका सूक्तिः आगता अस्ति, तस्य विषये वर्णनमस्ति वाल्मीकि रामायणे। वाल्मीकिः रामोक्ति माध्यमेन, वस्तुतः सा रामोक्तिः अस्ति, रामोक्ति माध्यमेन रामायणे किं वदति? जननी जन्मभूमिश्च स्वर्गादपि गरीयसी इति वाल्मीकिः। हाँ, एवं वचनमस्ति यदा भगवान् श्रीरामः लङ्का विजयं करोति तर्हि तत्र विभीषणस्य राज्याभिषेकं करोति। तर्हि लक्ष्मणः वदति भवान् स्वयम् अत्र शासनं किमर्थं न करोति? एषा लङ्का स्वर्णमयी अस्ति, सुवर्णलङ्का अस्ति। तर्हि श्रीरामः वदति अपि स्वर्णमयी लङ्का,
अपि स्वर्णमयी लंका न न मे मे लक्ष्मण रोचते। न मे लक्ष्मण रोचते। हे लक्ष्मण, मे इत्युक्ते मह्यम, हे लक्ष्मण मह्यम स्वर्णमयी अपि लंका अथवा स्वर्णमयी लंका अपि न रोचते। किमर्थम? जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। हाँ, स्वर्गः गरीयान् भवति, श्रेष्ठः भवति, तर्हि लंका तु तस्य सम्मुखे किमपि नास्ति, सुवर्णमयी अपि भवतु, किन्तु मम कृते जन्मभूमिः इत्युक्ते अयोध्यानगरी, अपि च जननी मम माता स्वर्गात् अपि श्रेष्ठा अस्ति, अधिका उत्तमा अस्ति। अतः अहं लंकायां साम्राज्यं कर्तुं न इच्छामि, अधिकारं कर्तुं न इच्छामि। तस्य पालनं विभीषणः करिष्यति। चतुर्दशसु भुवनेषु भूलोकः तथा स्वर्लोकः, स्वर्गलोकः, स्वर्गादपि गरीयसी, स्वर्ग इति आगतं खलु, स्वर्गलोक इति द्वे भुवौ प्रसिद्धे स्तः। हम जो बातचीत करते हैं व्यवहार में दो का ही नाम लेते हैं, पृथ्वीलोक और स्वर्गलोक। अतः एते द्वे भुवौ प्रसिद्धे स्तः। अग्रे अपि अभ्यासाः सन्ति। भाषाः किं वचनमस्ति? अन्त्यनिर्देशः प्रातिपदिकस्य इति स्वयं कुर्वन्तु। अत्र पर्यन्तम् अभ्यासः अस्ति। अग्रे वयं तृतीयः पाठः इति पाठं पठिष्यामः। हलन्त नपुंसकलिङ्ग शब्दानां पाठः अस्ति। अजन्त नपुंसकलिङ्ग शब्दानां पाठः अस्ति। शान्ति मन्त्रं कः वदति अस्मासु? आम्, श्वेता महोदया वदतु। अग्रे एकः एकः प्रतिवारं भिन्नः भिन्नः वक्तुं शक्नोति। वदतु। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। सर्वेभ्यो नमो नमः। नमो नमः। शुभ संध्या, शुभ रात्रि। नमो नमः। धन्यवाद महोदय। धन्यवाद। स्वागतम। शुभ संध्या, रात्रि। नमो नमः। नमो नमः। नमो नमः महोदय। नमो नमः। स्वागतम। शुभ संध्या, शुभ रात्रि। नमो नमः। नमो नमः।